प्रथमदिने छात्राः पठन्ति एकं हि ब्रह्म। द्वितीयदिने छात्राः पठन्ति द्वे अयने एकं हि ब्रह्म। तृतीयदिने छात्राः पठन्ति त्रयोगुणः द्वे अयने एकं हि ब्रह्म। चतुर्थदिने छात्राः पठन्ति चत्वारवेदा त्रयोगुणः द्वे अयने एकं हि ब्रह्म। पञ्चमदिने छात्राः पठन्ति पञ्चभूतानि चत्वारवेदा त्रयोगुणः द्वे अयने एकं हि ब्रह्म। षष्ठदिने छात्राः पठन्ति षड्स्वादः पञ्चभूतानि चत्वारवेदा त्रयोगुणः द्वे अयने एकं हि ब्रह्म। सप्तमदिने छात्राः पठन्ति सप्तदिनानि षड्स्वादः पञ्चभूतानि चत्वारवेदा त्रयोगुणः द्वे अयने एकं हि ब्रह्म। अष्टमदिने छात्राः पठन्ति अष्टलक्ष्म्यः सप्तदिनानि षड्स्वादः पञ्चभूतानि चत्वारवेदा त्रयोगुणः द्वे अयने एकं हि ब्रह्म। नवमदिने छात्राः पठन्ति नवरसाः अष्टलक्ष्म्यः सप्तदिनानि षड्स्वादः पञ्चभूतानि चत्वारवेदा त्रयोगुणः द्वे अयने एकं हि ब्रह्म। दशमदिने छात्राः पठन्ति दशदिशः नवरसाः अष्टलक्ष्म्यः सप्तदिनानि षड्स्वादः पञ्चभूतानि चत्वारवेदा त्रयोगुणः द्वे अयने एकं हि ब्रह्म। एकादशदिने छात्राः पठन्ति एकादश रुद्राः दश दिशः नवरसाः अष्टलक्ष्म्यः सप्तदिनानि षड्स्वादः पञ्चभूतानि चत्वारवेदा त्रयोगुणः द्वे अयने एकं हि ब्रह्म। द्वादशदिने छात्राः पठन्ति द्वादशमासाः एकादश रुद्राः दश दिशः नवरसाः अष्टलक्ष्म्यः सप्तदिनानि षड्स्वादः पञ्चभूतानि